भवतु शान्तिर्भवतु श्रीरस्तु कल्याणमस्तु शुभम् भूयात् हरिः ॐ छन्दः छन्दः प्रतिमा छन्दोपश्रेवायश्छन्दः पङ्कतिश्छन्दः उष्णिकछन्दो बृहते छन्दो नष्टपछन्दो बृहच्छन्दो गायत्रे छन्दस्त्रिष्टपछन्दो जगते छन्दः पृथिवी छन्दोऽन्तरिक्षम् छन्दो द्यौश्छन्दः समाश्छन्दो नक्षत्राणि छन्दो वाक्छन्दो मनश्छन्दः त्रिभिश्छन्दो हिरण्यम् छन्दो गौश्छन्दो जाच्छन्दो स्वच्छन्दः प्राणाय स्वाहा पानाय स्वाहा व्यानाय स्वाहा अम्बिके मालिके नमानयति कश्चन सा सस्यश्वतः सुभद्रिकान्ताम् पीलवासिनीम् ॐ गणानाम् त्वा गणपतिगुं हवामहे प्रियाणाम् त्वा प्रियपतिगुं हवामहे निधीनाम् त्वा निधिपतिगुं हवामहे वसो मम आहमजानि गर्भधमा त्वमजासि गर्भधम् गायत्री त्रिष्टुप् जगत्या नष्टुप् पङ्क्त्या सह बृहत्स्नेह ककुत्सोचेभिः शम्यन्तु त्वा द्विपदाजाश्चतुष्पदास्त्रिपदाजाश्च तत्पदाः विच्छन्दाजाश्च सछन्दाः शोचेभिः शम्यन्तु त्वा सह स्तोमाः सह छन्दस आवृतः सह प्रमारिषयः सप्तदैव्याः पूर्वेखाम् पन्थ मनुदृश्यधीरा अन्वालेभिरे रथो नरश्मिन् जज्जाग्रतो दूरमुदयति दैवम् तदो सुप्तस्य तथैवैति दूरङ्गमम् ज्योतिषम् ज्योतिरेकम् तन्मे मनः शिवसङ्कल्पमस्तु येन कर्माण्यपसो मनीखिलो जग्ने कृण्वन्ति विदधे कुधीराः यदपूर्वम् जक्षमन्तः प्रजानाम् तन्मे मनः शिवसङ्कल्पमस्तु जत्प्रज्ञानमुत चेतो धृतिश्च ज्योतिरन्तरमृतम् प्रजासु दशमान्नहृते किञ्चन तमनुया सुवर्धसे अयम् वेनश्चोदयत् पृष्णिगर्भा ज्योतिर्जरा यो रजसो प्रेमाने हिममपाघो सङ्गमे सोजस्य शेषन्न विप्रामतिभिर्हन्ते चित्रन्ते देवानामुदगाधने कञ्चत्सुर्मित्रस्य वरुणस्य